मनो बुद्ध्यहंकार चित्तानि नाह न च श्रोत्र जिह्वेन चक्राण नेत्री न च व्योम भूमिर्न तेजो न वायुः चिदानन्द रूपः शिवोऽहं शिवोऽहं चिदानन्द रूपः शिवोऽहं शिवोऽहं न च प्राणसंयो न वै पञ्चवायुः न वा सप्तधातु न वा पञ्चकोशा न वा क्वाणिवादं न चोपस्थपायुः चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ मधो नैव मेनैव मात्सर्यभावः न धर्मो न चार्धो न कामो न मोक्षः चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं न मृत्यु न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धुं न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं अहं निर्विकल्पो निराकाररूपो विभुक्ताच्च सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव मुक्तिर्न मेयः चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं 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 स्वस्ति।